मणिपुरे द्वितीय चरणात्मकेभ्यः मतदानेभ्यः नैर्वाचनिकानि प्रचाराभियानानि पराकाष्ठां भजन्ते। प्रधानमंत्री नरेंद्र मोदी अद्य मणिपुरे दृश्य-श्रव्य संवादतंत्र माध्यमेन जनसभां संबोधयिष्यति। सर्वेषां दलानां वरिष्ठाः नेतारः स्व प्रत्याशिभ्यः प्रचारकृत्येषु लग्नाः सन्ति। उत्तर प्रदेशे विधानसभा निर्वाचनानां षष्ठचरणस्य मतदानार्थं प्रचाराभियानानि अद्य सायं सम्पन्नानि भविष्यन्ति। भारतीय जनता पार्टी दलस्य पूर्व राष्ट्रीयः अध्यक्षः केन्द्रीय रक्षामंत्री च राजनाथ सिंह बलियायां संत कबीर नगरे च जनसभाः संबोधयिष्यति। यूक्रेने अवरुद्धान् भारतीयान् प्रत्यानेतुं शासनस्य ऑपरेशन गंगा युद्धस्तरे प्रवर्तते। बुखारेस्टस्य बुडापेस्टस्य च संघर्ष क्षेत्रेभ्यः 600 भारतीयान् स्वदेशम् आनेतुं विमानानि प्रस्थितानि। प्रधानमंत्री नरेंद्र मोदी गते अहोरात्रे यूक्रेन स्थितम् अभिलक्ष्य 3 उच्चस्तरीयानि उपवेशनानि आकारितानि। यूक्रेने घटनाक्रमम् अभिलक्ष्य भारतेन चिंता प्रकाशिता। UNAC इति संयुक्त राष्ट्र सुरक्षा परिषदः उपवेशने संयुक्त राष्ट्रे भारतस्य स्थायी प्रतिनिधि TS तिरुमूर्तिः रूस यूक्रेनयोः संघर्ष प्रसंगे सर्वविध हिंसा शत्रुताः समापयितुम् आहूतवान्। कनाडा देशेन रूसस्य अपरिष्कृत तैलायातः प्रतिबन्धितः। अंतर्राष्ट्रीय ओलंपिक समित्या रूस बेलारूसयोः प्रतिबन्धं प्रवर्तयितुम् अभियाचितम्। IOC संस्था खेल महासंघानि खेलायोजकान् च प्रतियोगितासु रूसीय बेलारूसीयान् क्रीडकान् नैव आमन्त्रयितुं निवेदितवती। अपरतः फीफा UEFA संस्थाभ्यां रूसस्य सर्वाणि राष्ट्रियदलानि खेलसंस्थाः च निलम्बयितुं निर्णीतम्। अभिवादये, अहमस्मि हेमलता। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज वार्ता प्रसारणे। अथ वार्ताः विस्तृतीकृताः। मणिपुरे द्वितीय चरणात्मकेभ्यः मतदानेभ्यः नैर्वाचनिकानि प्रचाराभियानानि पराकाष्ठां भजन्ते। राज्ये एतस्मिन् चरणे मार्च मासस्य 5 दिनाङ्के मतदानानि भविष्यन्ति। सर्वेषां दलानां वरिष्ठाः नेतारः स्व प्रत्याशिभ्यः प्रचारकृत्येषु लग्नाः सन्ति। अत्र क्रमे प्रधानमंत्री नरेंद्र मोदी अद्य मणिपुरे दृश्य-श्रव्य संवादतंत्र माध्यमेन जनसभां संबोधयिष्यति। गृहमंत्री अमित शाह अपि मणिपुरे थाउबले एकां जनसभां संबोधयिष्यति। भाजपा दलाध्यक्षः जगत प्रकाश नड्डा अद्य उत्तर प्रदेशस्य महाराजगंजे कुशीनगरे जनसभे संबोधयिष्यति। भारतीय जनता पार्टी इति दलस्य पूर्व राष्ट्रीयः अध्यक्षः केन्द्रीयः रक्षामंत्री च राजनाथ सिंहः बलियायां संत कबीर नगरे च जनसभाः संबोधयिष्यति। उत्तर प्रदेशे विधानसभा निर्वाचनानां षष्ठचरणस्य मतदानार्थं प्रचाराभियानानि अद्य सायं सम्पन्नानि भविष्यन्ति। एतस्मिन् चरणे मतदानानि मार्च मासस्य 3 दिनाङ्के भविष्यन्ति। अत्र गोरखपुरे अम्बेडकर नगरे, बलियायां बलरामपुरे, बस्त्यां देवरियायां, कुशीनगरे, महाराजगंजे, संत कबीर नगरे, सिद्धार्थ नगरे च आहत्य 57 विधानसभासनेभ्यः मतदानानि भविष्यन्ति। उत्तर प्रदेशे विधानसभा निर्वाचनानां 5 चरणात्मकानि मतदानानि सम्पन्नानि। अद्य सर्वाणि दलानि सर्वात्मना मतदातॄन् आक्रष्टुं प्रयतिष्यन्ते। प्रधानमंत्री नरेंद्र मोदी गतिशक्ति लक्ष्यं समेत्य 22,200तमाब्दीयस्य वित्त संकल्पनापत्रस्य समन्वयनम् अभिलक्ष्य आभासीय सम्मेलने प्रतिभागिनः संबोधितवान्। एतस्य वर्षस्य केन्द्रीये वित्त संकल्पनापत्रे घोषितायै प्रधानमंत्री गतिशक्ति राष्ट्रीय योजनायै गति प्रदानं संगोष्ठ्याः लक्ष्यम् आसीत्।
वाणिज्योद्योग मन्त्रालयस्य उद्योगान्तरिक व्यापार संवर्धन विभागेन वित्त संकल्पना पत्रस्य प्रस्तुतेः अनन्तरं स्वकीयं प्रथमम् आभासीय सम्मेलनम् आयोजितम्। श्री मोदी उक्तवान् यत् एतस्य वर्षस्य केन्द्रीयेन वित्त संकल्पना पत्रेण 21व्याः शताब्द्याः भारतस्य विकासगतिशक्तिः निर्धारिता अस्ति। प्रधानमन्त्री अवदत् यत् एतेन अनेके वृत्त्यवसराः उत्पन्नाः भविष्यन्ति इति आकल्प्यते। इस साल के बजट ने 21वीं सदी के भारत के विकास की गतिशक्ति निर्धारित कर दी है। इंफ्रास्ट्रक्चर पर आधारित विकास की यह दिशा हमारी अर्थव्यवस्था के सामर्थ्य में असाधारण वृद्धि करेगी। इससे देश में रोजगार की भी अनेक संभावनाएं बनेगी। यूक्रेने अवरुद्धान् भारतीयान् प्रत्यानेतुं शासनस्य ऑपरेशन गंगा युद्धस्तरे प्रवर्तते। विदेशमन्त्री डॉक्टर एस जयशंकरः अवदत् यत् बुखारेस्टस्य बुडापेस्ट् च संघर्षक्षेत्रेभ्यः 600 भारतीयान् स्वदेशम् आनेतुं विमानानि प्रस्थितानि। प्रधानमन्त्री नरेन्द्र मोदी गते अहोरात्रे यूक्रेन स्थितम् अभिलक्ष्य 3 उच्चस्तरीयानि उपवेशनानि आकारितानि। युद्धग्रस्तात् यूक्रेनात् भारतीय नागरिकान् प्रत्यानेतुं प्रवर्तितम् ऑपरेशन गंगा इत्यभियानं प्रधानमन्त्रिणा नरेन्द्र मोदिना सततं निरीक्ष्यते। श्री मोदी स्थितेः समीक्षायै पुनः उच्चस्तरीयम् उपवेशनम् आकारितवान्। सः अवदत् यत् प्रशासनं भारतीय नागरिकानां सुरक्षित प्रत्यावर्तनं सुनिश्चेतुं सर्वात्मना सततं कार्यं करोति। प्रधानमन्त्री अवदत् यत् 4 वरिष्ठाः मन्त्रिणः विशेषदूतत्वेन विभिन्न देशानां यात्रां करिष्यन्ति। अनेन पदक्षेपेन अभियानम् ऊर्जान्वितं भविष्यति। प्रधानमन्त्री नरेन्द्र मोदी स्लोवाकिया गणराज्यस्य प्रधानमन्त्रिणा साकं सम्भाषणं कृतवान्। प्रधानमन्त्री यूक्रेनात् भारतीय नागरिकाणां प्रत्यावर्तनाभियाने सहायतायै आभारं प्रकटितवान्। सः स्लोवाकिया गणराज्यं भूयोऽपि सहयोगं कर्तुं याचितवान्। प्रधानमन्त्री मोदी भारतपक्षतः विशिष्टदूतत्वेन केन्द्रीय मन्त्रिणः किरेन रिजिजू वर्यस्य प्रेषणसम्बद्धं निर्णयम् अपि सूचितवान्। सः यूक्रेने जायमानां हिंसां मानवीयसङ्कटं च अभिलक्ष्य दुःखं प्रकटितवान्। तेन भारतस्य संवादाय कृता अभ्यर्थना पुनः उदीरिता। प्रधानमन्त्री नरेन्द्र मोदी रोमानियायाः समकक्षेन समं दूरभाषमाध्यमेन सम्भाषणं कृतवान्। प्रधानमन्त्री यूक्रेनात् भारतीय नागरिकाणां प्रत्यावर्तनाभियाने सहायतायै तं प्रति आभारं प्रकटितवान्। तेन पारगमनपत्रं विना भारतीय नागरिकाणां रोमानियायां प्रवेशाय अपि च भारताय विशिष्ट विमानसेवानां सञ्चालनस्य कृते अनुमति प्रदानाय आभारः प्रकटितः। तेन पुनः सूचितं यत् केन्द्रीय मन्त्री ज्योतिरादित्य सिन्धिया भारतपक्षतः विशिष्टदूतत्वरूपेण प्रस्थास्यति, येन सह तत्र ऑपरेशन गंगा इत्यभियानस्य निरीक्षणं कर्तुं शक्ष्यति। रूस सीमायां रूस यूक्रेनयोः प्रतिनिधीनां युद्धविराम संवादः सम्पन्नः। रूसस्य स्पुतनिक इति शासकीय वार्ताभिकरणस्य अनुसारि यूक्रेनस्य राष्ट्रपतेः वोलोदिमीर जेलेन्स्की इत्यस्य कार्यालयेन शान्ति संवादे क्रीमिया डोनबासौ समेत्य सर्वेभ्यः क्षेत्रेभ्यः रूसीय सैनिकानां परावर्तनाय अध्यर्थितम्। यूक्रेने घटनाक्रमम् अभिलक्ष्य भारतेन चिन्ता प्रकाशिता। यूएनएससी इति संयुक्त राष्ट्र सुरक्षा परिषदः उपवेशने संयुक्त राष्ट्रे भारतस्य स्थायी प्रतिनिधिः टीएस तिरुमूर्तिः रूस यूक्रेनयोः संघर्ष प्रसंगे सर्वविध हिंसा शत्रुताः समापयितुम् आहूतवान्। कनाडा देशेन रूसस्य अपरिष्कृत तैलायातः प्रतिबन्धितः।
यूक्रेन संकटम् अभिलक्ष्य संयुक्त राष्ट्र महासभायाः आपत्कालिकं विशिष्टतम उपवेशनम् आकारितम्। महासभया तत्कालं विरामाय यथाशक्ति संयम पालनाय आहूतम्। अनया उक्तं यत् कूटनीतिः संवादः च सततं प्रवर्तेतराम्। In response, Ukraine has activated its right for self-defense according to the Article 51 of the UN Charter. The Russian troops are suffering losses: aircrafts, helicopters, tanks, trucks, personnel. The aggressor forces have already lost more than 5,000 in manpower during the first days of aggression. The General Assembly should be vocal in demanding from the Russian Federation to stop its offensive against Ukraine as an act of aggression against a sovereign and independent state, in demanding from Russia to immediately, completely and unconditionally withdraw its forces from the territory of Ukraine within its internationally recognized borders, in demanding from the Russian Federation to reverse the decision related to the status of certain areas of Donetsk and Lugansk regions of Ukraine, in demanding full compliance with the provisions of international humanitarian law. सम्पूर्णेऽपि देशे अद्य महाशिवरात्रि पर्व सोल्लासं सश्रद्धं च आमान्यते। अस्मिन् अवसरे श्रद्धालवः मन्दिरेषु भगवतः शिवस्य अर्चनां कुर्वन्ति। उत्तरप्रदेशस्य वाराणस्यां जनाः काशी विश्वनाथस्य मन्दिरं प्राप्नुवन्ति। श्रद्धालवः गङ्गायां स्नानमपि कुर्वन्ति। श्रद्धालवः प्रयागराजे अपि स्नानं कुर्वन्ति। राजधान्यां दिल्ल्यां मन्दिराणि सज्जितानि भवन्ति। दिल्ल्याः शिवमन्दिरेषु बृहन्मात्रायां श्रद्धालूनां सम्मर्दः दृश्यते। एतत् वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।